हरिः ॐ ॐ भूः ॐ भुवः ॐ स्वाहा ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तन्वाशन्तमया गिरिशन्ता विचाकशीः जामिखुङ्गिरिशन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरितरतां कुरु माहि गोसेः पुरुखं जगद शिवेरवचसा त्वा गिरिशाच्छाब्बदामसि यथा नः सर्वमिज्जगदयक्ष्मग् सुमना असद अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखग अहिंश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनग्मुरुदरा अभितो दिक्षु श्रिताः सहस्रशो वैखाग्मुहेडयीमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नुदहार्जः सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अधोजे अस्य सतवानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्ण्योर्जाम जाश्च ते हस्त एकवः पराता भगवो गप विद्यन्धनुः कपर्दिनो विशल्यो बाणवाहुत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरसमान् वृणक्तु विश्वतः अथो ज इखुरिस्तवारे असमन्निधेहितम् अवतत्यधनुष्ट्वग्मो सहस्राक्षशते खुदे निशीर्जशल्यानामुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय विष्णवे उभाभ्यामुत ते नमो बाहुभ्यान्तव धन्वने मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितम् मानो बधिः पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तो केतनये मान आयुखे मानो गोकुमानो अश्वे खुरीरिखः मानो वीरान् रुद्रभामिनो बधिरिह विकमन्तः सदमित्वाहवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो
हरिकेशेभ्यः पशूनां पतये नमो नमः शक्तिञ्जराय द्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगदां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय खदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोघाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिने ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिल इखुधिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिगाग्मुसद्भ्यो मुष्णदां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो श्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्तिभ्यश्च वो नमो नम उगणाभ्यस्त्रगृह्हतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातापतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीत्रेभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निकादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः
शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिविविष्टाय च नमो मे दुष्टमाय चेकुमते च नमो रसवाय च वामनाय च नमो बृहते च परिखीयसे च नमो वृद्धाय च सवृद्धे च नमोऽग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्राय च शीभ्राय च नमः ऊर्म्याय च पशवन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्हाय च नमो जगन्याय च बुज्ञाय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्जाय च खल्याय च वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुखेणाय च शूरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमृषाय च नमो निखङ्गिणे चेकुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कुप्याय च भट्याय च नमो वीर्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो बर्ह्याय च बर्ह्याय च नमो वात्याय च रेखम्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च पार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः शक्र्याय च फेन्याय च नमः शिकत्याय च प्रभाष्याय च नमः दिग्भूषिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नम ईरिण्याय च प्रपथ्याय च नमो व्रजाय च गोष्ठ्याय च नमस्तल्याय च गेशाय च नमो हृरज्याय च निवेक्ष्याय च नमः काट्याय च गह्वरेष्ठाय च नमः सुख्याय च हरित्याय च नमः
पाग्मुसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्ध्याय च सूर्ध्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः ईकुकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वः किरीटेभ्यो देवानाग्निहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षीणत्केभ्यो नमः आनिरेहतेभ्यः ग्रापे अन्धसस्पते दरिद्रनीललोहित आसाम्रजानां मेघां पशूनां भेर्मारोन्मोचनः किञ्चन ममद इमा रुद्राय तवसे कपर्दिने क्षयध्वीराय प्रभरा महेमतिः यथा शमसद्विपदे च दुःखपदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनुः शिवा विश्वाः भेखजी शिवारुतस्य भेखजी तयानो मृडजीवसे परिणो रुद्रस्य हेतुर्भृणुक्तो पारित्वे खस्य दुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तनुख्वमेढस्तोकायतनयाय मृड मे दुष्टमा शिवतमा शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय वृत्तिं वसान आचरपिनाकं बिभ्रदागहि विकीर्द्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुहेतयोन्यमसमन्निवपन्तु ताः सहस्राणि सहस्रशोभाभोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्याम् ते खाग्मुसहस्रयोजने बधन्वा नितन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवा अधि ते खाग्मुसहस्रयोजने वधन्वा नितन्मसि नीलग्रीवाः शितिकण्ठादिवग्मो रुद्रा उपश्रिताः ते खाग्मुसहस्रयोजने वधन्वा नितन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः ते खाग्मुसहस्रयोजने वधन्वा नितन्मसि जे वृक्षे कुशक्पिञ्जरा नीलग्रीवाभिलोहिताः ते खाग्मुसहस्रयोजने वधन्वा नितन्मसि जे भूतानामधिपतयोऽभिशिखासः कपर्दिनः ते खाग्मुसहस्रयोजने वधन्वा नितन्मसि जे पथां पथि रक्षय ऐलवृदा आयुर्जुधः ते खाग्मुसहस्रयोजने वधन्वा नितन्मसि जे तीर्थानि प्रचरन्ति शिखाहस्तानि खङ्गिणः ते खाग्मुसहस्रयोजने वधन्वा नितन्मसि जेन्ने कुपि विद्यन्ति पात्रे कुपिबतो जनान् ते खाग्मुसहस्रयोजने वधन्वा नितन्मसि ज एतावन्तश्च भूयाग्मुसश्च दिशो रुद्रावितस्थिरे ते खाग्मुसहस्रयोजने वधन्वा नितन्मसि
नमोऽस्तु रुद्रेभ्यो जे दिवि जे खाम्बरिखमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जे काम्बात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्याञ्जेखा मन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः ॐ स्वाहा ॐ भुवः ॐ